प्रतिज्ञा हेतु दृष्टान्तः इति तावदेव अलं भवति निर्णयाय अनुमिति प्राप्त्यर्थमिति मीमांसा वेदान्तिनो वदन्ति। किन्तु अन्ये तु सर्वे पंच अवयवान् सामान्येन अंगीकुर्वन्ति। किन्तु जैन दर्शने दश अवयवाः सन्ति, इतोपि पंच अवयवाः अधिकाः इति दृश्यन्ते। जैन दर्शनं जैन न्याय प्रक्रियायां तत्र ये अधिकाः यथा प्रतिज्ञा इति अत्रापि अस्ति प्रतिज्ञा। प्रतिज्ञानन्तरं प्रतिज्ञा विभक्तिः इति अवयवः एकः योजितः। प्रतिज्ञा विभक्तिः विभक्ति इत्युक्ते प्रतिज्ञायां विभागः भवति इत्यर्थः। विभक्ति शब्दस्य अर्थः अत्र विभागः इति। प्रतिज्ञायामपि पुनः विभागं कृत्वा वदति इत्यादि द्रष्टव्यम्। एवं तृतीय अवयवः हेतुः इति। चतुर्थ अवयवः हेतुविभक्तिः। हेतौ अपि यदि प्रश्नः भवति तत्रापि प्रश्नः भवति चेत् तस्य विभागं कृत्वा वक्तव्यं भवति इत्यर्थः। विभक्ति शब्दस्य स एव अर्थः। पञ्चम अवयवः विपक्षः। प्रतिज्ञां कृत्वा हेतुनिर्देश अनन्तरं यदि कश्चन विपक्षः भवति विपक्षस्यापि निर्देशः भवतु इति। षष्ठ अवयवत्वेन विपक्षप्रतिषेधः। विपक्षस्य प्रतिषेधः कर्तव्यः। अनन्तरं दृष्टान्तः सप्तम अवयवत्वेन। अष्टम अवयवः आशंका। दृष्टान्तेऽपि यदि संशयः जायेत तत्र आशंका जायेत, अत्र आशंका। नवम अवयवत्वेन आशंका निषेधः। दशम अवयवत्वेन निगमनमिति। दश अवयवाः सन्ति इति जैनमते अस्ति। अन्यत्र सर्वत्र पञ्च अवयवाः इत्येव प्रयुज्यन्ते। तत्र मुख्यः अवयवः प्रतिज्ञा एव। कुतः इत्युक्ते प्रतिज्ञाम् आरभ्य एव अग्रे न्यायप्रवृत्तिः, अन्ते च प्रतिज्ञया एव उपसंहार प्रतिज्ञादर्थस्यैव निगमनेन उपसंहारः इति। प्रतिज्ञालक्षणं च साध्यनिर्देशः प्रतिज्ञा इति। साध्यस्य निर्देशः यदा पर्वतो वह्निमान् इति साध्यस्य निर्देशः क्रियते, साध्यनिर्देशः प्रतिज्ञा। उदाहरण सामर्थ्यात् साध्य साधनं हेतुः। तत्र साध्य साधने साध्यस्य सिद्धौ उदाहरण सामर्थ्यात् इत्युक्ते व्याप्ति सामर्थ्यात् इत्यर्थः। उदाहरण स्थानं भवति व्याप्तेरपि स्थानम्। एवं उदाहरण साधर्म्यात् उदाहरणस्य समानधर्मत्वात्। अन्वय दृष्टान्ते एवं भवति। उदाहरणस्य साधर्म्यं भवति अन्वय दृष्टान्ते। यत्र यत्र धूमः तत्र तत्र वह्निः इति अन्वय दृष्टान्तः। तत्सत्त्वे तत्सत्त्वम् इति। तेन साधर्म्यात् उदाहरणे अन्वय दृष्टान्तेन साधर्म्यात् साध्य साधनं हेतुः। साध्यस्य सिद्धिः हेतुरिति आख्यायते, हेतुरिति कथ्यते। अतः तत्र हेतोः लक्षणम् एवमेव भवति। साध्येन साधनेन सह हेतुना च सह कश्चन सम्बन्धः भवेतेव। तेनैव सम्बन्धेन हेतु साध्ययोः सम्बन्धो भी ज्ञायते। स सम्बन्धः व्याप्त्या ज्ञायते इत्यर्थः। व्याप्तिज्ञानमेव तत्र सम्बन्धज्ञानस्य कारणं भवति।
यः व्याप्तिं न जानाति, व्याप्ति अनभिज्ञः चेत् अनुमानं कर्तुं न पारयति, तस्य सामर्थ्यं नास्ति, स योग्यः नास्ति, अनुमानकर्ता न भवितुमर्हति। अतः उदाहरण सामर्थ्यात्, उदाहरण साधर्म्यात्, उदाहरणेन सह साधर्म्यं भवति, समानधर्मता भवति। यथा यत्र यत्र धूमः तत्र तत्र वह्नि इति महानसे, महानस उदाहरणस्थानं दृष्टान्तस्थानमस्ति, तत्र हेतुरपि अस्ति, हेतु धूमः अस्ति, तथैव वह्निरपि दृश्यते एव, तेन साधर्म्यं भवति पक्षस्य, पक्षस्य साधर्म्यं केन भवति, दृष्टान्तस्थानेन भवति। अतः पक्षेऽपि धूमः दृश्यते, अतः किं वक्तव्यं, तत्रापि अग्निरस्ति इति वक्तव्यम्। एवमेव हेतोः लक्षणं भवति। तथा वैधर्म्यात् इत्युक्ते पूर्वस्मिन् सूत्रे अन्वयदृष्ट्या साधर्म्यमुक्तम्, उदाहरण साधर्म्याद् इत्युक्तम्, अत्र उदाहरण वैधर्म्यादिति, वैधर्म्य व्यतिरेकः, तदभावे तदभावः, वह्नि अभावे धूमस्यापि अभावः महाह्रदे, ह्रदे दृश्यते जलाशयात्, तत्र वह्निर्नास्ति इत्यतः धूमोऽपि नास्ति इति। तदुदाहरणद्वयं, हेतुद्वयं भवति, व्यतिरेक उदाहरणेन अन्वय उदाहरणेन द्विधा हेतुर्भवितुमर्हति इति। साध्य साधर्म्यात् तद्धर्मभावी दृष्टान्तः उदाहरणम्। अत्र यद्यपि साध्य शब्दः प्रयुक्तः, तथापि अत्र साध्य इत्युक्ते पक्षः इति वक्तव्यम्। साध्यस्थाने पक्षः इति अर्थः, विवक्षित अर्थः पक्षः इति। पक्षसाधर्म्यात्, उदाहरणस्य लक्षणमिदं, पक्ष समानधर्मत्वात् तद्धर्मभावी दृष्टान्तस्थानम् उदाहरणम् इत्युच्यते। उदाह्रियते इति उदाहरणं, तद् स्थानम् उदाह्रियते, तत् स्थानं दृष्टान्तस्थानं, तत्र दृष्टः अन्तः निर्णयः, यत्र एकस्मिन् स्थाने संशयः जायते, इदानीं पर्वते वह्निरस्ति वा न वा इति संशयः, अन्यस्मिन् स्थाने निश्चयः अस्ति, निश्चयस्थानं भवति सपक्षः इति, निश्चितः साध्यः निश्चितः यत्र स सपक्षः भवति, सपक्षः एव दृष्टान्तत्वेन उपादीयते। इदानीं दृष्टान्तस्थानं यद्भवति तत्र पक्षसाधर्म्यात्, पक्षेन साधर्म्यं, पक्षसाधर्म्यं किं, पक्षे हेतुरस्ति इति पक्षधर्मता एव पक्षसाधर्म्यं, पक्षधर्मता। पर्वतो वह्निमान् इत्यत्र पक्षः कः, पर्वतः, पर्वते वह्नित्व साध्ये साधनीये हेतुरस्ति धूमः, अतः धूमवान् अयं पर्वतः, पर्वते धूमः अस्ति इत्यतः पर्वतस्य अयं विशेषधर्मता पक्षता, सा पक्षता तो धूमेन ज्ञायते इति, तद् धूमवान् पर्वतः इति प्रथमं ज्ञायते। तेन साधर्म्यमस्ति, पक्षेन साधर्म्यमस्ति महानसस्य, पाकशालायाः साधर्म्यं वर्तते, पाकशालायामपि धूमः दृश्यते, धूमः तत्र प्रवर्तते इति, अतः तत्र अग्निरपि दृश्यते एव, अतः धूमदर्शनेन पर्वत पक्ष साधर्म्येन महानसस्य साधर्म्यं सिद्धं भवति, तत्र तेनैव तद्धर्मभावी दृष्टान्तः इत्युक्ते पक्षधर्मभावी, पक्षधर्मसम्बन्धेन दृष्टान्तः भवति। यदि पक्षता तत्र न दृश्यते चेत् दृष्टान्तं
दृष्टान्तं तथा न उन्नीयते पक्षसम्बन्धः धूमः भवेदेव अन्यथा दृष्टान्तस्थानं तद् न भवति एतावत् सादृश्यमस्ति तावदेव यथा पक्षः तथैव स्थानं यद् वर्तते तदेव स्थानम् उदाहरणस्थानं भवति दृष्टान्तस्थानं भवति अतः अत्र साध्यसाधर्म्यादिति न किमित्युक्ते साध्यस्य अत्र संशयः जातः वर्तते संशयानः एव अनुमानं करोति इदानीं निश्चयः भवति चेत् तत्र अनुमानस्य आवश्यकता एव नास्ति अतः साध्यसाधर्म्य अत्र निश्चयः न पक्षसाधर्म्यात् पक्षेन सह दृष्टान्तस्य साधर्म्यमस्ति इति पक्षसाधर्म्यात् तद्धर्मभावी पक्षे यः धर्मः धूमादिकं तद् तत्रापि वर्तते उदाहरणस्थानेऽपि वर्तते इति कृत्वा उदाहरणम् एवं भवति इति एवं पक्षसाधर्म्यादपि उदाहरणं भवति पक्षवैधर्म्यादपि उदाहरणं व्यतिरेक उदाहरणं भवति तद् विपर्ययाद्वा विपरीतम् पक्ष विपर्ययादित्युक्ते पक्षवैधर्म्यात् पक्षसाधर्म्यादपि उदाहरणं भवति पक्षवैधर्म्यादपि उदाहरणं भवति यत्र वह्निर्नास्ति तत्र धूमोऽपि नास्ति इत्यपि उदाहरणं भवति वैधर्म्यादपि उदाहरणं भवति पक्षेन तस्य सम्बन्धः न ये केवल व्यतिरेकी अनुमाने व्यतिरेक उदाहरणमेव लभ्यते अन्वय उदाहरणं न लभ्यते एव अतः तत्र व्यतिरेकी उदाहरणं द्रष्टव्यम् महाह्रदस्थानं दृष्टान्तस्थानं भवति व्यतिरेक उदाहरणदृष्ट्या अग्निर्तत्र नास्ति धूमोऽपि नास्ति तद् विपर्ययात् पूर्वोक्त विपर्ययात् पक्ष वैधर्म्यादित्यर्थः साधर्म्य वैधर्म्य अन्वय व्यतिरेकः भवति साधर्म्य वैधर्म्येन तद्विपर्ययात् पक्ष वैधर्म्यात् विपरीतमपि उदाहरणं भवति वैधर्म्य युक्तमपि उदाहरणं भवति इत्यर्थः अनन्तरं चतुर्थ अवयवः उपनयः उदाहरणापेक्षः तथा इति उपसंहारः न तथा इति वा साध्यस्य उपनयः अत्र उपनय विषये उदाहरणेन सह संदिग्ध साध्यवान् आसीत् पक्षः इदानीं स पक्षः परामर्शेन सह निश्चित साध्यवान् जातः निश्चित साध्यवान् अस्ति कथम् उदाहरणेन व्याप्त्या उदाहरणेन व्याप्ति विशिष्ट पक्षधर्मदा ज्ञानेन व्याप्ति विशिष्ट पक्षधर्मदा ज्ञानं परामर्शः इत्युच्यते तेन व्याप्ति विशिष्ट पक्षधर्मदा ज्ञानेन यत्र यत्र धूमः तत्र तत्र अग्निः यथा महानसं तथा च अयं पर्वतः इति उदाहरण अपेक्षः उदाहरण अपेक्षा इत्युक्ते यथा महानसं तथा इति तदेव वाक्येन अभिनयति उदाहरण अपेक्षः तथा इति उपसंहारः तथा च अयं पर्वतः अतः किं भवति तत्र यथा एव महानसे वह्निधूमयोः साहचर्य प्राप्तं दृश्यते स्पष्टं दृश्यते तथैव अत्रापि धूमः अस्ति इत्यतः वह्नेरपि साहचर्यं तत्र वर्तते अतः धूमस्य वह्ने साहचर्य नियम भङ्गः अत्र नास्ति नियमः वर्तते इति कारणात् तथा इति उच्यते स नियमः सा व्याप्तिः तत्र अस्ति
सा एव व्याप्तिः अत्रापि उपनयति उपनयति इति सम्बन्धं करोति इत्यर्थः। ततः आरभ्य महानसाद् आरभ्य पर्वतपर्यन्तम् आगच्छति तथा इति उपसंहारः। एवं भवति अन्वयदृष्टान्ते। यदि व्यतिरेकदृष्टान्तेन चेत् न तथा इति। यथा महाह्रते वह्निर्नास्ति धूमोऽपि नास्ति, न तथा पर्वतः, अयं पर्वतः न तथा, यथा महाह्रतः तथा न। कुतः? अत्र धूमः अस्ति इति कारणतः तथा न भवति। एवं व्यतिरेकदृष्टान्तेन उपनयः, अन्वयदृष्टान्तेनापि उपनयः, व्यतिरेकदृष्टान्तेनापि उपनयः। न तथा इति वा साध्यस्य उपनयः, साध्यस्य सम्बन्धेन पक्षे उपनयः भवति। अतः अनन्तरम् अयं पर्वतः वह्निमान् अयं पर्वतः इति निश्चयः, अनन्तरं निगमनं भवति, निर्णयः भवति। तथा इति उक्त्वा तथा च अयं पर्वतः तस्मात् तथा इति। अतः यतः एवं पर्वतः धूमवान् अस्ति, महानसोऽपि धूमवान् अस्ति, धूमवतः पर्वतस्य धूमवतः महानसस्य च साधर्म्यं वर्तते। यथा महानसः तथा अयं पर्वतः, तस्मात् तथा। हेत्वपदेशात् प्रतिज्ञायाः पुनर्वचनं निगमनम्। अन्ते हेतोः अनुवादं कृत्वा अपदेशात्, हेतोः अनुवादं कृत्वा हेतु अपदेशात् प्रतिज्ञायाः पर्वतो वह्निमान् इति प्रतिज्ञायाः पुनर्वचनम्, अन्ते पुनर्वचनं निगमनम् इत्युच्यते। निगमयति इत्युक्ते निश्चयं करोति इत्यर्थः। तथा पर्वतः वह्निमान् धूमात् यथा महानसं तस्मात् तथा, तथा च अयं पर्वतः तस्मात् तथा। धूमात् पर्वतो वह्निमान् अस्ति इति। हेतु अपदेशात् प्रतिज्ञायाः पुनर्वचनं निगमनम् इति। यद् सर्वं सर्वत्र कर्तव्यमिति नियमः नास्ति। पञ्च अवयव प्रयुक्त वाक्यं प्रयोगाय भवति इति सामान्य नियमः। वस्तुतः प्रतिज्ञा हेतुः उदाहरणं त्रयमेव प्रयुज्यते सामान्यदृष्ट्या। प्रतिज्ञा भवति, प्रतिज्ञा तु अवश्यं कर्तव्या भवति, अनन्तरं हेतुः, उदाहरणम्, उपनयः, निगमनं यदि आवश्यकं चेत् तथा क्रियते। सर्वं मिलित्वा पञ्च अवयववाक्यं प्रयुज्यते। अस्यैव नाम तर्कः न्यायः इति। इतः परं तर्कस्य लक्षणमस्ति। अवयव अनन्तरं तर्कः। अविज्ञाततत्त्वे अर्थे कारणोपपत्तितः तत्त्वज्ञानार्थम् ऊहः तर्कः। तर्क्यन्ते प्रमिति विषयीक्रियन्ते इति तर्काः इत्युक्तं पदकृत्ये। अत्र तर्कशब्दस्य अर्थः यथार्थज्ञानं न भवति। तर्कः इत्युक्ते विपर्ययज्ञानी अस्ति, अप्रमा अस्ति। संशय विपर्यय तर्कभेदात् अप्रमा अस्ति। किन्तु तथापि प्रमाणे अस्य उपयोगः महान् वर्तते। तर्कं विना प्रमाणसिद्धिः, विशेषतः अनुमानसिद्धिर्न भवति। अतः तर्कस्य उपयोगः तत्र युज्यते वा। अविज्ञाततत्त्वे अर्थे, न विज्ञातः अविज्ञातः तादृशतत्त्वं, तत्त्वम् इत्युक्ते विषयः इत्यर्थः।
अविज्ञात तत्त्वे अविज्ञात विषये अर्थे अविज्ञात इदानीं संशयापन्नः विषयः अनुमानस्य विषयः तस्मिन् अर्थे तादृशे विषये तादृशे स्थाने कारण उपपत्तितः प्रयोजकस्तर्कः इत्युच्यते। कारण उपपत्तितः यादृशेन कारणेन श्रोता सम्यक् ज्ञातुं शक्नोति तादृश कारणेन सह वक्तव्यम्। युक्तिः इत्युच्यते सामान्य भाषया कारणेन सह वक्त कार्यकारणसम्बन्धमेव अस्तु इति न, येन केनापि सम्बन्धेन तत्र निश्चयः भवेत्, तादृशसम्बन्धेन कारणेन तर्कः प्रयोक्तव्यः। तर्कसङ्ग्रहे किम् उक्तं? व्याप्य आरोपेण व्यापकारोपस्तर्कः यदि वह्निर्न स्यात् धूमोऽपि न स्यात् इति उदाहरणमस्ति। अत्र पर्वतो वह्निमान् धूमात् इति प्रयुक्ते कश्चन पृच्छति, कश्चन तत्र पृच्छति, तर्कं करोति। किं तर्क्यते तेन? धूमः अस्तु वह्निर्मास्तु। धूमः दृश्यते खलु, सत्यम्, अङ्गीकुर्मः। धूमः अस्तु वह्निर्मास्तु, तत्र को दोषः इति यदि तर्क्यते, तेन परेण तर्क्यते चेत् तत्र प्रयोजकस्तर्कः आनेतव्यः। प्रयोजकवाक्यमित्युच्यते प्रयोजकतर्कः उपपत्तिः आनेतव्यः। कुतः? पर्वतो वह्निमान् धूमात्, यत्र यत्र धूमः तत्र तत्र वह्निरिति स्वयं स जानाति। इदानीम् अनुमानकर्ता तु स्वयं जानाति, किन्तु यं प्रति अनुमानस्य प्रयोगः, परार्थ अनुमान प्रयोगः, सः यदि पृच्छति धूमः अस्तु वह्निर्मास्तु इति यदि चेत् तर्क आवश्यकः। विना तर्कं तद् अग्रे गन्तुं न शक्यते। अतः अनुकूलस्तर्कः प्रयोजकस्तर्कः इत्यादि उच्यते। व्याप्य आरोपेण व्यापकारोपस्तर्कः। कुतः इत्युक्ते वस्तुतः तत्र वह्नि अभावः नास्ति, धूम अभावः अपि नास्ति, वस्तुतः नास्ति तत्र। कुतः? धूमस्य सत्त्वादेव दृश्यमानत्वादेव तत्र वह्नेर्सत्त्वम् अस्ति। वह्नेः सत्त्वम् अङ्गीकर्तव्यं भवति, अन्यथा धूमस्य उत्पत्तिर्नास्ति। यदि तेन उच्यते धूमः अस्तु अग्निर्मास्तु एवम् उच्यते चेत् तस्मिन् काले तर्कस्य आवश्यकता भवति। तदा उच्यते, इदं वाक्यम् उच्यते, यदि वह्निर्न स्यात्, अर्थात् को अर्थः? वह्निरस्ति। यदि वह्निर्न स्यात् इत्युक्ते संभावित अर्थः, संभावनायां यदि प्रयोगः। यदि वह्निर्न स्यात्, यदि वह्निर्न भविष्यत्, धूमोऽपि न भविष्यत् इत्यस्मिन् अर्थे सामान्यवाक्येन यदि वह्निर्न स्यात् धूमोऽपि न स्यात्। इदं वाक्यं प्रमाणं न, इदं वाक्यं स्वतः प्रमाणं न। कुतः प्रमाणं न इति? कुतः? कारणं किम्? इदं वाक्यं प्रमाणं न इत्युच्यते। तर्के प्रयुज्यमानं वाक्यं प्रमाणं न भवति। कुतः इत्युक्ते अत्र निषेधात्मक नकारस्य नञः प्रयोगः। वह्निर्न स्यात् इत्युक्तं, धूमोऽपि न स्यात् इत्युक्तं। धूमस्य दर्शनं तु प्रत्यक्षतः एव अस्ति, अतः धूमो न स्यात् अस्य को अर्थः? धूमः अस्ति एव। यदि धूमः अस्ति वह्निरपि अवश्यं भवति, अतः न स्यात् इति निषेधात्मकत्वात्। वस्तुतः वर्तमाने वस्तुनि निषेध शब्दस्य प्रयोगः, नञः प्रयोगः, अतएव तद् प्रमाणं न भवति। तर्कवाक्यं प्रमाणं न भवति, स्वतः प्रमाणं न भवति।
अतः व्याप्य आरोपेण व्यापक आरोपस्कृतः तर्कः यदि वह्निर्न स्यात् धूमोऽपि न स्यात् इत्येव उच्यते कारण उपपत्तितः। अत्र कारणं किमुक्तं? वह्निरेव धूमस्य कारणमिति। वह्निर्न स्यात् धूमोऽपि न स्यात्। यदा पिता न स्यात् पुत्रोऽपि न स्यात्। अयं पुत्रः जातः दृश्यते, अस्य अवश्यं पिता भवति एव। स यदि पुत्रः वदति न मम पिता नास्ति इति वदति चेत् तत् प्रमाणं भवति वा? न भवति। पिता अवश्यमेव भवति। पितुः अस्तित्वं विना पुत्रस्य जन्म न भवति। एवमेव अनुकूलतर्कः, अयम् अनुकूलतर्कः भवति। कारण उपपत्तितः अनुकूलतर्कः प्रयुज्यते। तद् किमर्थं प्रयुज्यते इत्युक्ते यद्यपि तर्कः स्वयम् अप्रमाणं भवति तथापि अप्रमा भवति, तदापि तत्त्वज्ञानार्थम् ऊहः क्रियते। तत्त्वज्ञानार्थम् अस्य वाक्यस्य प्रयोगः क्रियते। तत्त्वज्ञानम् आवश्यकं, तत्त्वज्ञानार्थमेव प्रवृत्तिः। अतः अत्र अनुकूलस्तर्कप्रयोगेन तत्त्वज्ञानं क्रियते इति मत्वा तत्त्वज्ञानार्थं तर्कस्य प्रयोगः। अनन्तरं निर्णयः इति अन्ते तर्कानन्तरं तर्कनिर्णय। विमृश्य पक्षप्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः। एवं पंच अवयवान् प्रयुज्य यदि आवश्यकं चेत् तर्कस्यापि प्रयोगेण विमृश्य विमर्शनं कृत्वा। कथं विमर्शः कर्तव्यः? पक्षप्रतिपक्षाभ्यां। पक्षः सिद्धान्तः, प्रतिपक्षः पूर्वपक्षः। पक्षप्रतिपक्षाभ्यां सम्यक् विमर्श्य अर्थस्य अवधारणं तत्त्वज्ञानम् अर्थस्य निश्चयः एवमेव एतत् इति निश्चयः। एवमेव एतत् इति अर्थावधारणं यथा क्रियते तस्यैव नाम निर्णयः इति। निर्णयस्तु एकस्य वाक्येन न भवति। यदि वेदवाक्यं भवति चेत् आप्तवाक्यं भवति चेत् तत्तु प्रमाणमेव, स्वतः प्रमाणमिति। वेदवाक्यं तु प्रमाणं भवति। किन्तु सामान्यवाक्यानां तथाविध प्रमाणत्वं नास्ति इति कृत्वा तत्र प्रमाणत्व अवधारणाय, प्रामाण्य अवधारणाय पक्षप्रतिपक्षाभ्यां विमर्शः कर्तव्यः, विमर्शनीयः स विषयः। वेदेपि तादृशः विषयः विमर्शनीयः एव भवति। वेदेपि दृश्यते। यदि आवश्यकता चेत् मीमांसादि ग्रन्थेभ्यः सोऽपि विषयः विमर्शनीयः। तो विमर्श्य पक्षप्रतिपक्षाभ्याम् अर्थावधारणं क्रियते इति स निर्णयः इत्युच्यते। एतावत् पर्यन्तं प्रथमाध्याये प्रथमाग्निकं समाप्तं। निर्णयपर्यन्त पदार्थानां विचारः अत्र। अनन्तरं कथा भवति। कथा त्रिधा कथा भवति। वादकथा, जल्पकथा, वितण्डकथा इति। तदस्ति पदार्थेषु अन्तर्भूतः। एतत् सर्वं कस्मै प्रयोजनाय भवति? तत्त्वनिर्णयाय भवति। तत्त्वनिर्णय अङ्गानि एव एतानि भवन्ति। कथा नाम किं भवति? सामान्यदृष्ट्या अस्माकं कथा इत्युक्ते कथनमित्यर्थः। वचनमेव कथा भवति। रामकथा, कृष्णकथा इत्युक्ते कथा इति इतिहासः, तेषां जीवनम् इत्यादिकं भवति पूर्वापरभावेन। किन्तु अत्र कथा इत्युक्ते नानावर्तृक पूर्वोत्तरप्रतिपादकवाक्यसन्दर्भः कथा इत्युच्यते। कथायाः लक्षणमेव भवति नानावर्तृकः। तस्यां कथायां वक्तारः नाना भवन्ति, एकाधिकाः भवन्ति। तत्र
भाष्ये उक्तं बृहदारण्यक भाष्ये भगवत्पाद शंकराचार्य भगवत्पादैरुक्तं का नाम परिषदिति। तत्र परिषत् द्वौ वा त्रयो वा पञ्च वा दश वा परिषद् भवन्ति। धर्म सूक्ष्म निर्णये परिषद् व्यापार इष्यते। धर्मस्य सूक्ष्म स्थिति निर्णये परिषद् व्यापारः कर्तव्यः इति। आचार्यैरेव उक्तं परिषद् व्यापारः कर्तव्यः, चर्चा कर्तव्या इति। धर्म सूक्ष्म निर्णयम् यदि इच्छन्ति चेत् तो परिषद् व्यापारः इष्यते। तस्यां परिषदि कति जनाः भवेयुः तैरेव निर्दिष्टः। तत्र एकः इत्यपि अस्ति इति मन्ये। द्वौ त्रयो वा पञ्च वा दश वा इति भवेत्। वकारेण इतोपि अधिकं भवितुमर्हति। एतद् मिलित्वा परिषद् इति उच्यते। परिषदि यः व्यापारः परिषद् व्यापारः तेन तत्त्वनिर्णयः भवति इत्यर्थः। अतः सूक्ष्म धर्म सूक्ष्म निर्णये सर्वेषाम् अधिकारः नास्ति। अहं पण्डितः इति मत्वा अहमेव धर्म सूक्ष्म निर्णयं करोमि इति मतिर्मास्तु इति। कुतः तैरेव अन्यत्र उक्तं सुनिपुणानामपि सूक्ष्म अपराध दर्शनात्। सुनिपुणानामपि सूक्ष्म अपराध दर्शनात्। अतः सूक्ष्म निर्णये एकलः निर्णयः न कर्तव्यः। परिषद् व्यापार इष्यते एव। ब्रह्मसूत्र भाष्ये अस्ति एवं सुनिपुणानामपि सूक्ष्म अपराध दर्शनात्। सुनिपुणाः अपि कदाचित् सूक्ष्म अपराधं कुर्वन्ति। सूक्ष्म तेषां दोषः भवति एव व्यवहारकाले वा तत्तद् विषये निर्णये वा। अतः एतादृशेषु विषयेषु परिषद् व्यापार इष्यते एव। शास्त्रार्थः कर्तव्यः। नानावक्तृक पूर्वोत्तर प्रतिपादक वाक्य संदर्भः कथा। नानावर्तृक पूर्वोत्तर प्रतिपादक वाक्य संदर्भः कथा इति उच्यते। सा च कथा त्रिधा भवति। तत्र प्रथमा वातः प्रमाणतर्क साधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्ष प्रतिपक्ष परिग्रहः वातः। वादस्य इदं लक्षणं। वादकथायां संवादः भवति। परस्पर समानयोरेव अथवा समान विचारधारायां ये वर्तन्ते समान सिद्धान्तिनः समान विचारे संवादः भवति। अद्यत्वे डिबेट् इति वदामः। सामान्येन डिबेट् संवादः एव भवति। वादः तत्र तत्त्वनिर्णयार्थमेव वादः प्रवर्तते। किं किम् आवश्यकं वादे? वादस्य नियमः अयं प्रमाण तर्क साधन उपालम्भः। प्रमाणैरेव वस्तु उपस्थापनं भवति। यत् किञ्चिदुच्यते प्रमाणैरेव वक्तव्यम्। पूर्वपक्षो वा अस्तु सिद्धान्तो वा अस्तु प्रमाणः तदनुकूल तर्कोपनयः। पूर्वोक्ततर्काणाम् उपनयः ऊहः कर्तव्यः प्रमाण तर्कैः। निष्प्रमाणं किमपि न वक्तव्यं, तर्कहीनमपि न वक्तव्यम्। एवं प्रमाण तर्क साधनैः उपालम्भः। उपालम्भः इत्युक्ते तेनैव लब्धस्वरूपः, तेनैव तस्य प्रवृत्तिर्भवति। सिद्धान्त अविरुद्धः, सिद्धान्त विरुद्धः वादः न भवति।
सिद्धांत अविरुद्धः पूर्वनिश्चित सिद्धान्तः ये अस्ति यदा वैदिकानां यदि वाद प्रवर्तते चेत् वेदमेव तेषां प्रमाणं भवति वेद सिद्धांत अनुसारेण वाद प्रवर्तते वादकथायाम् एवं भवति पूर्वं प्रमाणग्रन्थानां निश्चयं कुर्वन्ति वादिनः मिलित्वा प्रमाणग्रन्थाः एते भवन्ति इति निश्चयं कृत्वा अनन्तरं तदनुसारेण वादं कुर्वन्ति इदानीं कुम्भमेलायां दिनद्वयम् अस्माकं तत्र वादकथा आसीत् सम्यक् अभवत् तत्र तादृशः वादः भवति एकैकं विषयं निश्चित्य तत्र एकः पूर्वपक्षी भवति अपरः सिद्धान्ती भवति अनन्तरं प्रमाणैः विषयोपस्थापनम् एकैकस्य भवति एवं चर्चा सम्यक् प्रवर्तते अस्माकं भारतीय दर्शनानामिति न भारतीय संस्कारे एव एवमस्ति वयं तु यत्र कुत्रापि विवादः प्रवर्तते विवादस्य निवारणार्थं निर्णयार्थं युद्धादिकं न कुर्मः युद्धादिकं तु प्रथमं न भवति संवादेन निर्णेतुं प्रथमं प्रयत्नः तथा भवति अतः संवादेनैव तस्य निर्णयः भवति तस्मिन् काले बहवः वादिनः आसन् विपक्षाः अपि बहवः आसन् किन्तु ये सिद्धान्तिनः अथवा वेदवादिनः आसन् ते तु कदापि विपक्षान् न मारितवन्तः युद्धेन वा अन्येन प्रकारेण वा अपि तु भवन्तः आगच्छन्तु वयं संवादं कुर्मः भवतः सिद्धान्ते किं किम् अस्ति तत्र दोषाः के इत्यादि नियमेन पञ्चावयव प्रयुक्त तर्क प्रयुक्त नियमेन वयं वादं कुर्मः यदि निर्णयः भवति चेत् अङ्गीकुर्मः इति एव आसीत् पूर्वस्मात् कालादारभ्य अनन्तरं ये जनाः एतादृशव्यवहारे असमर्थाः अभवन्निति चिन्तयामः तादृशी बुद्धिः नासीत् विश्वासः नासीत् अतः यदि विरोधः भवति चेत् विरोधिनः मारणमेव येन केनापि प्रकारेण युद्धादिना तत्र मारयन्ति स्म तदेव तेषां व्यवहारः प्रवर्तते किन्तु वस्तुतः शान्त्या अहिंसया परस्परं मानसम्मानेन सर्वे मिलित्वा यदि वादं कुर्वन्ति चेत् सर्वेषां दोषाणां परिहारः पक्षविपक्षाणां परिहारः अपि भवितुमर्हति यदि तादृशाः भवन्ति चेत् अद्यत्वे लोकाः एवं न कुर्वन्ति केवलं विवादार्थं डिबेट् कुर्वन्ति प्रयोजनं किमपि न सिद्ध्यति अतः प्रमाणतर्कसाधन उपालम्बेन आचार्यैरपि तथैव कृतम् अत्र युद्धादीनाम् आवश्यकता एव नास्ति यदि संवादेन कार्यसिद्धिर्भवति चेत् युद्धादिना किम् आवश्यकता एव नास्ति बुद्धिमतां तु युद्धस्य अपेक्षा नास्ति ये मन्दबुद्धिनः सन्ति मन्दबुद्धि इत्युक्ते ज्ञानं न अङ्गीकुर्वन्ति ज्ञाने विश्वासः येषां नास्ति तेषां कृते युद्धस्य उपयोगिता भवति किन्तु ज्ञानं ये अङ्गीकुर्वन्ति विचारविमर्शादिकम् अङ्गीकुर्वन्ति चेत् तेषां कृते तु युद्धस्य आवश्यकता एव नास्ति अतः प्रमाणतर्कसाधनोपालम्बः सिद्धान्त अविरुद्धः पूर्वनिश्चित सिद्धान्त विरोधेन मास्तु सिद्धान्त अविरुद्धः भवेत् पंच अवयव उपपन्नः इत्यादि अत्र अस्ति पंच अवयव उपपन्नः क्रमेण भवितव्यं यत्किञ्चित् उक्त्वा यत्किञ्चित् वक्तव्यं यत्किञ्चित् प्रमाणेन इति न क्रमशः प्रतिज्ञा भवतः प्रतिज्ञा का इति प्रथमं प्रतिज्ञा श्रूयते अनन्तरं तत्र हेतुरस्ति प्रतिज्ञा भवति चेत् हेतुरपि भवेत् हेतुरस्ति दृष्टान्तः
अनन्तरं निर्णयः इत्यादिकं भवति। अतः पञ्चावयव उपपन्नः पक्षप्रतिपक्षपरिग्रहः वादः। पक्षप्रतिपक्षपरिग्रहं कृत्वा या कथा प्रवर्तते सा वादः, सा कथा भवति वादः इति। वादस्य इदं लक्षणं भवति। उत्तमा कथा भवति वादकथा, सम्यक् भवति। अत्र विरोध परस्परविरोधस्यापि अवकाशः नास्ति। विरोधस्तु न भवति एव, अत्र प्रमाणैरेव निर्णयः भवति। अत्र विरोधस्य का आवश्यकता, तत् नास्ति एव। अतः सर्वं सुस्थिरं भवति अस्मिन्। यथोक्त उपपन्नः छलजादिनिग्रहस्थानसाधनोपालम्भः जल्पः। पूर्वोक्तस्य अनुवृत्तिरत्र यथोक्तोपपन्नः इत्युच्यते। यथोक्तोपपन्नः इत्युक्ते प्रमाणतर्कसाधन उपालम्भः सिद्धान्त अविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रह उपपन्नः इत्यर्थः। पक्षप्रतिपक्षपरिग्रहेण तावत्पर्यन्तम् उपपन्नः तेन युक्तः, किन्तु ततः किञ्चित् अधिकं दृश्यते। अत्र छल जाति निग्रहस्थान साधनोपालम्भः, तद् सर्वम् अग्रे वक्ष्यमाणमस्ति लक्षणं छलस्य जातेः निग्रहस्थानानां। तत्रैव पश्यामः तदुपालम्भः साधनोपालम्भः जल्पः। जेतुमिच्छया परपक्षदूषणमात्रं भवति वितण्डा इति। अत्र तु स्वपक्ष स्थापयितुं, स्वपक्षमेव स्थापयितुं प्रयतन्ते चेदुमिच्छया। या कथा भवति तस्य नाम जल्पः इति। तत्र छलादीनां प्रयोगः अवश्यं भवति, जेतुमिच्छा अस्ति इति कारणतः। अनन्तरं सप्रतिपक्षस्थापनाहीनः वितण्डा। स एव जल्पः। जल्पस्य लक्षणमुक्तं पूर्वोक्त लक्षणेन। सः प्रतिपक्षस्थापनाहीनः वितण्डा। पक्षप्रतिपक्षौ न स्थापयति इत्यर्थः। वितण्डकथायां परपक्षदूषणमात्रं करोति, स्वपक्षमपि न स्थापयति, परपक्षस्यापि स्थापनं न करोति। पूर्वपक्षः कः सिद्धान्तः कः इति स्थापयित्वा तयोः विश्लेषणं करोति इति न। पक्षप्रतिपक्षचिन्तनमेव नास्ति। प्रतिपक्षस्थापनहीनः इत्यर्थः पक्षप्रतिपक्षस्थापनहीनः इति। प्रतिपक्षं स्थापयति चेत् पक्षस्यापि स्थापनं कर्तव्यं, तदपि न करोति। स्वपक्षः इति किमपि नास्ति, तथापि केवलं खण्डनमेव करोति, परदूषणमात्रं करोति। परदूषणमात्रं करोति चेत् वितण्डा नाम भवति। अत्र प्रश्नः, यदि वातः जल्पः वितण्डा इति त्रिधा कथा वर्तते, सामान्येन शिष्टजनानां वातः एव कथा, एका कथा। यदि चेत् द्वयोः अत्र निर्देशस्य कारणं किम्? जल्पकथायाः एवं वितण्डकथायाः निर्देशस्य हेतुः कः? तस्य आवश्यकता एव नास्ति, तद् मास्तु। अशिष्टानाम् इति कृत्वा त्यज्यतां नाम। किन्तु अत्र उक्तं भाष्यकार टीकाकारादिभिः, अत्र यद्यपि वादकथैव अनुसरणीया शिष्टैः, तथापि यदि आवश्यकता चेत् तत्त्वज्ञान परिपालनार्थं परिरक्षणार्थं आवश्यकता
अस्ति चेत् जल्पविदण्ड आश्रयणमपि कर्तव्यम् इति इत्यतः अत्र निर्देशः। यदि वादकथायां स प्रतिपक्षः न आगच्छति, वादकथां न इच्छति चेत् आवश्यकता भवति जल्पस्य विदण्डस्य, तथा कर्तव्यमिति। जल्पविदण्ड आश्रयणमपि तत्त्वज्ञानपरिरक्षणार्थं कर्तव्यम्, तत्त्वज्ञानपरिरक्षणार्थं संरक्षणार्थं कर्तव्यम्। अतः स्वधर्म स्वसिद्धान्त संरक्षणार्थं यदि आवश्यकता, प्रथमं वादकथया एव कुर्मः, यदि न भवेत्, न अङ्गीकरोति परपक्षः, तदा चेत् जल्पविदण्डयापि कथा कर्तव्या। यथा बीजसंरक्षणार्थं, बीजवपनं कृतं, तस्य संरक्षणं कर्तव्यं, तदा कण्टकशाखादीनाम् आरोहणं क्रियते। तत्र परितः परिधिं कृत्वा तत्र कण्टकादि आरोहणं क्रियते। किमर्थं? तद् आवश्यकता नास्ति, बीजसंरक्षणार्थं क्रियते। बीजवपनम् अभवत् इत्यतः कण्टकादीनामपि उपयोगः क्रियते। तदेव अत्र कथायां तात्पर्यं नास्ति, जल्पकथायां वा विदण्डकथायाम् अस्माकं तात्पर्यं नास्ति, किन्तु तत्त्वसंरक्षणार्थं, तत्त्वज्ञानं ते आक्रमन्ते चेत् तथा मास्तु, तदा न अङ्गीकुर्मः इति यदि आक्रमणरूपेण वदन्ति चेत्, वादकथां न अङ्गीकुर्वन्ति चेत्, तदा जल्पकथया वा विदण्डकथया वा कर्तव्यम्। स्वपक्षस्य निर्देशस्य आवश्यकता न, सः न अङ्गीकरोति, अतः तस्य एव खण्डनं कर्तव्यं, तस्य निन्दा एव कर्तव्या, खण्डनं कर्तव्यं। लक्ष्यं किम् इत्युक्ते, यदि यदि शत्रुर्न भवेत्, प्रयोजनं किम्? आक्रमणं न भवति, तदा शत्रोः नाशः कर्तव्यः इति। अतः यदि अङ्गीकरोति चेत् समीचीनं, तेनैव कुर्मः, संवादेनैव कुर्मः। नाङ्गीकरोति, तथा तु विदण्डया अपि परिरक्षणीयं तत्त्वज्ञानम् इति, यथार्थज्ञानं परिरक्षणीयं। तस्य खण्डनं करोति चेत् स निन्दितः, लज्जितः, ततः धावति, प्रतिगच्छेत् इति दृष्ट्या, केवलं तेनैव दृष्ट्या तत् कर्तव्यं। तेनैव कर्तव्यमिति न, विदण्डया एव कर्तव्यमिति न, जल्पेनैव कर्तव्यमित्यपि न, वादेनैव कर्तव्यं, किन्तु यदि न भवेत् तत्त्वज्ञानार्थं कर्तव्यमिति एतैः समाधानमुक्तं। किमर्थम् अत्र निर्देशः इति, अस्माकं प्रयोजनाय न भवति इति कुतः निर्देशः, लक्षणनिर्देशः इत्युक्ते जल्पेनापि कर्तुं शक्यते, विदण्डयापि कर्तुं शक्यते इति। एतावत्पर्यन्तं कथाविषये चर्चा। इतः परं हेतु आभासाः भवन्ति। हेतु आभासः पञ्च अवयवेषु हेतु तृतीय अवयवत्वेन अस्ति। हेतु निर्देशकाले अत्यन्त सावधानेन भवितव्यम्। कदाचित् हेतुः हेतुर्न भवति, हेतुवत् आभासते इति हेतु आभासः। वस्तुतः हेतुर्न, साध्यं साधयितुम् असमर्थः हेतुः हेतु आभासः इत्युच्यते। हेतुरिव दृश्यते, व्याप्तिः इत्यादिकं भवति, किन्तु वस्तुतः साध्यं साधयितुं स हेतुः समर्थः न, निरर्थकः हेतुः। अतः अत्र हेतु आभासस्य ज्ञानं कर्तव्यमेव। यदि भवन्तः चर्चां कर्तुम् इच्छन्ति, वादकथाम् इच्छन्ति चेत् हेतु आभासाः के भवन्ति इति ज्ञातव्यम्। अतः हेतु आभासानां निर्देशः। सव्यभिचार विरुद्ध प्रकरण समसाध्य समकालातीताः हेत्वाभासाः
एते पंच हेत्वाभासाः इति शब्दान्तरेण तर्कसङ्ग्रहात् उक्ताः, शब्दान्तरेण एव उक्ताः अत्र, किन्तु तत्र समानता अस्ति। प्राचीन न्यायानुसारेण एते शब्दाः भवन्ति, एतानि नामानि भवन्ति सव्यभिचार विरुद्ध प्रकरण सम साध्य सम कालातीताः इति हेत्वाभासः। अनैकान्तिकः सव्यभिचारः व्यभिचारेण सह वर्तते इति सव्यभिचारः साध्य अभाववत् वृत्तित्वम्। तथैव सव्यभिचारः इति व्यभिचारेण सह वर्तते। साध्य अभावस्थलेपि हेतुरस्ति, यत्र साध्यं नास्ति तत्र हेतुरस्ति चेत् व्यभिचारः। हेतुना कुत्र भवितव्यं? साध्यस्थले एव भवितव्यं। यत्र वह्निरस्ति तत्रैव धूमोऽपि अस्ति। वह्नि अभावस्थलेपि धूमः दृश्यते चेत् धूमेन वह्नेः सिद्धिर्न भवति, अतः व्यभिचारस्थानम् अस्ति तत्र। अनैकान्तिकः सव्यभिचारः। अनैकान्तिक इत्युक्ते एकान्तिकः न, निश्चयेन भवति इति न। कदाचित् भवति खलु, किन्तु कदाचित् न भवत्यपि। एकत्र भवति अन्यत्र न भवति। एकान्तिकः न। एकान्तिक इत्युक्ते नियमेन भवति चेत् एकान्तिक इत्युच्यते। अनेकान्तिकः नियमेन न भवति, स एव सव्यभिचारः इत्युक्तः पर्यायत्वेन। अत्र विपक्षशून्यः साध्याभाववत् वृत्ति। विपक्षशून्यः, विपक्षः नास्ति, साध्य अभाववद् वृत्ति। साध्य अभावस्थले वृत्तिः यस्य हेतोः, स हेतुः हेत्वाभासः। साध्यस्थले भी अस्ति, साध्य अभावस्थले भी अस्ति। यथा पर्वतो वह्निमान् प्रमेयत्वात् इति उदाहरणम्। पर्वतो वह्निमान् प्रतिज्ञा, प्रमेयत्वादिति हेतुः। यथा महानसम् इत्यादिकं वक्तुं शक्यते। प्रमेयः कुत्र वर्तते? सर्वत्र सर्वं वस्तु प्रमेयं वर्तते। प्रमेयत्वात् इत्युक्ते पुस्तकमपि प्रमेयं, घटः अपि प्रमेयः, भवनमपि प्रमेयम्, आकाशः अपि प्रमेयः, जलमपि प्रमेयः। सर्वत्र प्रमेयत्वं वर्तते। प्रमेयस्य को अर्थः? प्रमाणेन ज्ञातुं योग्यः विषयः प्रमेयः। प्रमाणस्य विषयः प्रमेयः। येन केनापि प्रमाणेन यत्किञ्चित् ज्ञायते एव, अतः सर्वं प्रमेयं भवति। अतः प्रमेयत्वादिति हेतुः यद्यपि पर्वते वर्तते, पर्वतोऽपि प्रमेयः, वह्निरपि प्रमेयः, प्रमेयत्वादिति हेतुः वर्तते। वह्नेः प्रमेयत्वस्य सम्बन्धो वर्तते। महानस दृष्टान्तमपि लभ्यते। यथा महानसं, तत्र प्रमेयत्वमपि अस्ति, वह्निरपि अस्ति। वह्निरस्ति महानसे इति मत्वा प्रमेयत्वमपि अस्ति। किन्तु यत्र वह्नि अभावः जलाशयादौ तत्रापि प्रमेयत्वमस्ति, सर्वत्र प्रमेयत्वमस्ति। अतः तेन व्यभिचारः, हेतोः व्यभिचारः साध्यस्थले भी अस्ति, सपक्षस्थले भी अस्ति, किन्तु विपक्षः नास्ति। विपक्षः नास्ति, प्रमेय अभावस्थानं न लभ्यते। विपक्षः किं भवति? तत्सत्त्वे तत्सत्त्वमिति अन्वयदृष्टान्तेन। विपक्षे तु तदभावे तदभावः इति। वह्नि अभावः, यत्र वह्नि अभावः तत्र हेतोरपि अभावः भवेत्। यदा महाह्रते हृदे तडागे भवति, वह्निर्नास्ति, धूमोऽपि नास्ति, किन्तु तडागे वह्निर्नास्ति, प्रमेयस्तु अस्ति। प्रमेय सत्वं प्रमेय तडाग जलाशयमपि प्रमेयमेव भवति, जलाशयस्यापि प्रमेयत्वात्। अतः तत्र अस्ति इति कारणतः व्यभिचारः साध्य अभाववद् वृत्तित्वम्।
न प्रमाणेन ज्ञातुं शक्यते, चक्षुषा ज्ञातुं शक्यते। चक्षुषः विषयः प्रमेयः। साध्यसम्बन्धस्य अत्र कथा नास्ति। प्रमेयत्वादिति पर्वतो भगिनीमान् इति प्रतिज्ञा। यदा पर्वतो भगिनीमान् इति अन्यत्र प्रति पर्वतो भगिनीमान् धूमात्, एवमेव पर्वतो भगिनीमान् प्रमेयत्वात् निराकर्तुं न शक्यते। अनुमानं प्रयोगः सम्यक् अस्ति, किन्तु तत्र दोषः कः? यत्र यत्र धूमः तत्र तत्र वह्निरस्ति इति सामान्यं, यत्र वह्नि अभावः तत्र धूमाभावः इत्यपि अस्ति। विपक्षः ह्रदः लभ्यते, ह्रद इत्युक्ते तडागः लभ्यते अथवा समुद्रादिकं लभ्यते, वह्निर्नास्ति धूमोऽपि नास्ति। अतः तत्तु सद्हेतुरस्ति, तेन साध्यस्य सिद्धिर्भवति। किन्तु अत्र दोषः कः? यत्र यत्र वह्निः तत्र तत्र प्रमेयः इत्यस्ति। यत्र यत्र वह्निः, महानसे वह्निरस्ति प्रमेयत्वमिव अस्ति, श्मशाने वह्निरस्ति प्रमेयत्वमस्ति, हवनकुण्डे अपि वह्निरस्ति प्रमेयत्वमस्ति, सर्वत्र अस्ति। किन्तु यत्र वह्नि अभावः तत्र प्रमेयत्व अभावः इति भवेत्, किन्तु यत्र वह्नि अभावः तत्रापि प्रमेयः तिष्ठति। अतः तस्य व्यभिचारः क्रियते। न ज्ञातं वा? तत् तर्कसङ्ग्रहः पुनः अभ्यासः कर्तव्यः। सामान्य बुद्ध्या ज्ञातुं शक्यते। यत्र हेतुना साध्यस्य सिद्धिर्भवति तयोः साहचर्यनियमः भवेत्। साहचर्यनियमो व्याप्तिरित्यर्थः। यदि नियमेन भवेत्, तेषां सहभवनं नियमेन भवेत्। यदि न भवति, नियमेन भवति इति बहुत्र अन्वयदृष्टान्तः लभ्यते, किन्तु तस्य अर्थः कः? यत्र वह्निर्न भवेत्, वह्निर्न भवेत् चेत् धूमोऽपि न भवेत्, तदेव साहचर्यनियमस्य अर्थः। यदि वह्निर्भवति धूमः न भवति तदा व्यभिचारः। यथा वह्निर् न भवति धूमः भवति चेत् तथोपि व्यभिचारः। अत्र तु वह्निर्न भवति ह्रते, किन्तु प्रमेयत्वं तु भवति एव, वह्निं विनापि भवति। अतः प्रमेयत्वेन हेतुना वह्निं साधयितुं न शक्यते इत्यर्थः। वह्नि अभावस्थलेऽपि हेतोः सत्त्वात् एवं भवति। अतः व्यभिचार सामान्यरूपेण व्यभिचार साध्य अभाववद् वृत्तित्वं व्यभिचारत्वं सामान्यं न भवति। अस्य साध्य अभाववद् वृत्तित्व इति व्याप्ति साध्य अभाववत् अवृत्तित्वम् इति पूर्वपक्ष व्याप्तिरस्ति। साध्य अभावस्थले वृत्तिर्मास्तु इति व्याप्तिः। साध्य अभावस्थलमस्ति महाह्रदादि, तत्र धूमस्य वृत्तिर्मास्तु। एतद् एतां व्याप्तिं स्वीकृत्य एव पञ्चलक्षणी नाम एकः ग्रन्थः वर्तते। केवलं साध्य अभाववत् अवृत्तित्वम् इति व्याप्तिलक्षणं पूर्वपक्षव्याप्तिरस्ति। व्याप्तिलक्षणं स्वीकृत्य तत्र एकः ग्रन्थः केवलम् अस्मिन् विषये वदति। नव्यन्याये तत्त्वचिन्तामणौ अस्ति। इतः अनन्तरं वयं तु तथैव पठामः, पञ्चलक्षणी आदि पञ्चलक्षणी सिद्धान्तलक्षणी तदस्ति। विस्तरेण उक्तं साध्याभावदवृत्तित्वं किं किम् अस्ति तत्र दोषाः इति अत्र भवतु नाम। अनैकान्तिकः सव्यभिचारः इति सिद्धान्तम् अभ्युपेत्य तद्विरोधी विरुद्धः। विरुद्धः इत्युक्ते एकं सिद्धान्तं स्वीकृत्य, पूर्वं स्वीकृत्य वेदादि सिद्धान्तं शब्दप्रमाणम् इत्यादिकं स्वीकृत्य तद् विरोधी तद् विरुद्धम् उच्यते चेत् स हेतुः विरुद्धः हेतुः इति। प्रमाणान्तरेण यदि निश्चयः भवति चेत् तथापि एवं अत्र किं भवति, सपक्षः न लभ्यते। विरुद्धे सपक्षः न लभ्यते। सपक्षः किं भवति, दृष्टान्तः। दृष्टान्तस्थानं
न लभ्यते। यदा शब्दः नित्यः, शब्दः नित्यः कृतकत्वादिति, कृतकमिति कार्यत्वात् इत्यर्थः। इदानीं व्याप्तिरेव न लभ्यते। शब्दः नित्यो वा अनित्यो वा इति विवादः। मीमांसकाः वदन्ति शब्दः नित्यः इति, नैयायिकाः वैशेषिकाः अन्ये वदन्ति शब्दः अनित्यः इति। मीमांसकानाम् अनुमानमिति न, तेषां पक्षं स्वीकृत्य एवं भवति, उदाहरणत्वेन, सरल उदाहरणत्वेन भवति। शब्दः नित्यः, किन्तु हेतुकः कृतकत्वात्। इदानीं व्याप्तिं यदा पश्यामः, दृष्टान्तस्थानं पश्यामः, व्याप्तिं स्वीकृत्य दृष्टान्तस्थानम् आवश्यकं। तेनैव व्याप्तिर्नास्ति चेत् अनुमानम् अग्रे गन्तुं न शक्यम्। यत्र यत्र कृतकत्वं, यत्र यत्र धूमः तद्वत् यत्र यत्र कृतकत्वं तत्र तत्र नित्यत्वम् इति भवेत्। साध्यं किमस्ति? नित्यत्वं। हेतुः कृतकत्वम् इति। अतः यत्र यत्र कृतकत्वं तत्र तत्र नित्यत्वम् इति भवेत्। दृष्टान्तस्थानं कुत्र लभ्यते? यत्र कृतकत्वमपि अस्ति नित्यत्वमपि अस्ति। कुत्रापि लभ्यते वा? कृतकत्वम् इत्युक्ते कार्यम् इत्यर्थः, प्रोडक्ट्, प्रोड्यूस्ड्। कृतकत्वम् अस्ति चेत् नित्यत्वं न भवति, सपक्षः दृष्टान्तस्थानं न लभ्यते। तो व्याप्तिरेव न चलति, व्याप्तेः अर्थः एव न ज्ञातः। अतः विरुद्धः अयं हेतुः। नित्यत्वकृतकत्वयोः विरोधः। यत्र कृतकत्वं तत्र अनित्यत्वं तिष्ठति, यत्र अकृतकत्वं तत्रैव नित्यत्वं भवति। नित्यशब्दस्य अर्थः स एव भवति। प्रागभाव अप्रतियोगित्वं प्रध्वंसाभाव अप्रतियोगित्वं वा नित्यत्वमिति। प्रागभाव प्रतियोगी यः न भवेत्, प्रध्वंसाभाव प्रतियोगी च यः न भवेत्, स एव नित्यः इति पदकृत्य अस्ति, तर्कसङ्ग्रह पदकृत्य अस्ति। प्रागभाव अप्रतियोगित्वं प्रध्वंसाभाव अप्रतियोगित्वं वा नित्यत्वम् इति। अतः तदत्र न लभ्यते इति कृत्वा विरुद्धः अयं हेतुः। हेतुत्वेन दृश्यते किन्तु व्याप्तिर्न ज्ञातुं शक्यते इति सिद्धान्तम् अभ्युपेत्य तद्विरोधी विरुद्धः इति। न्यायदर्शने हेतु आभासानां विचारः एव महान् वर्तते, अत्यन्त जटिलः। अत्र तु सामान्येन सरलभाषया सरलरूपेण विचारं कुर्मः, किन्तु वस्तुतः हेतु आभासविचारः न्यायदर्शने वर्तते। तत् अत्यन्तं ज्ञातव्यः विषयः, उपाधेयः विषयः। इत्युक्ते वयं व्यवहारे अपि कदाचित् साध्यं साधयितुं हेतुं कुर्वन्तः विरुद्धहेतूनेव स्वीकुर्वन्ति, अज्ञात्वा, अज्ञानेन भ्रमेण वा। तथा मा भूतिति। अस्तु, अग्रे पुनः विचारं कुर्मः। एतावत्पर्यन्तं द्वितीयहेत्वाभासः सव्यभिचारविरुद्धः इति। ॐ पूर्णमतः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ॐ।